ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच अथ सर्वगुणोपेतः कालः परमशोभनः यर्ह्येवाजनजन्मर्क्षं शान्तर्क्षग्रहतारकम् दिशः प्रसेदुर्गगनं निर्मलोडुगणोदयं महीमङ्गलभूयिष्ठपुरग्रामौ व्रजाकरा नद्यः प्रसन्नसलिलाह्रदाजलरुहः श्रियः द्विजालिकुलसन्नादस्तबकावनराजयः ववौ वायुः सुखस्पर्शपुण्यगन्धवः शुचिः अग्नजश्च द्विजातीनां शान्तास्तत्र समिन्धत मनांस्यासन् प्रसन्नानि साधूनामसुरद्रुहा जायमाने जने तस्मिन्ने दुर्दुन्दुभयो दिवि जगुः किन्नरगन्धर्वास्तुष्टुवुः सिद्धचारणाः विद्याधर्यश्च न नृतुरप्सरोभिः समन्तदा मुमुचुर्मुनयो देवाः सुमनांसि मुदान्विताः मन्दं मन्दं जलधरा जगर्जुरनुसागरम् निशीथे तमबुद्भूते जायमाने जनार्दने देवक्यां देवरूपिण्यां विष्णुः सर्वगुहाशयः आविरासीद्यथा प्राच्यां दिशेन्दुरिव पुष्कलः तमद्भुतं बालकमम्बुजेक्षणं चतुर्भुजं शङ्खगदार्युधायुधम् श्रीवत्सलक्ष्मं गलशोभिकौस्तुभं पीताम्बरं सान्द्रपयोदसौभगं महार्हवैदूर्यकिरीटकुण्डलत्विषः परिष्वक्तसहस्रकुन्तलम् उद्दामकाञ्च्यङ्गदकङ्कणादिभिर्विरोचमानं वसुदेव ऐक्षत सविस्मयोत्फुल्लविलोचनो हरिं सुतं विलोक्यानकदुन्दुभिस्तदा कृष्णावतारोत्सवसम्भ्रमोऽस्पृशन् मुदा द्विजेभ्यो युतमाप्लुतो गवाम् अथैनमस्तौ दवधार्य पूरुषं परन्नताङ्गकृतधीकृताञ्जलिः स्वरोचिषा भारतसूतिका गृहं विरोचयन्तं गतभीः प्रभाववित् वसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषः प्रकृतेः परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनु त्वं ह्यप्रविष्टः प्रविष्ट इव भाव्यसे यथेमे विकृता भावास्तथा ते विकृतैः सह नानावीर्याः पृथग्भूता विराजञ्जनयन्ति हि सन्निपत्य समुत्पाद्य दृश्यन्तेऽनुगता इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवः एवं भवान् बुद्ध्यनुमेयलक्षणैः ग्राह्यैर्गुणैः सन्नपि तद्गुणाग्रहः अनावृतत्वाद् बहिरन्तरन्न ते सर्वस्य सर्वात्मन आत्मवस्तुनः य आत्मनो दृश्यगुणेषु सन्निधि व्यवस्यते स्वव्यतिरेकतो बुधः विनानुपादन्न च तन्मनीषितं सम्यग्यतस्त्यक्तमुपाददत्पुमान् त्वत्तोऽस्य जन्मस्थितिसंयमान् विभो वदन्त्यनीहादगुणादविक्रियात् त्वयीश्वरे ब्रह्मणि नो विरुध्यते त्वदाश्रयत्वादुपचर्यते गुणैः सत्त्वं त्रिलोकस्थितये स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मनः सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णं तमसा जनात्यये त्वमस्य लोकस्य विभोरिरक्षिषुः गृहेऽवतीर्णोऽसि ममाखिलेश्वरः राजन्यसंज्ञासुरकोटियूथपैः
निर्व्योह्यमानानि हनिष्यसे च मूः अयं त्वसभ्यस्तव जन्मनो गृहे श्रुत्वाग्रजांस्तेऽन्यवधीत् सुरेश्वर सतेऽवतारं पुरुषैः समर्पितं श्रुत्वाधुनैवाभिसरत्युधायुधः श्रीशुक उवाच अथैनमात्मजं वीक्ष्य महापुरुषलक्षणं देवकी तमुपाधावत् कंसाद्भीता शुचिस्मिता देवक्युवाच रूपं यत्तत्प्राहुरव्यक्तमाद्यं ब्रह्मज्योतिर्निर्गुणं निर्विकारं सत्तामात्रं निर्विशेषं निरेहं सत्त्वं साक्षाद्विष्णुरध्यात्मदीपः नष्टे लोके द्विपरार्धावसाने महाभूतेष्वादिभूतं गतेषु व्यक्ते व्यक्तं कालवेगेन याते भवानेकः शिष्यते शेषसंज्ञः योऽयं कालस्तस्य ते व्यक्तबन्धो चेष्टामाहुश्चेष्टतेजेन विश्वं निमेषादिर्वत्सरान्तो महीयान् तन्त्वेषानं क्षेमधाम प्रपद्ये मर्त्यो मृत्युव्यालभीतः पलायन् लोकान् सर्वान् निर्भयन्नाध्यगच्छत् त्वत्पादाब्जं प्राप्य यदृच्छयाद्य स्वस्थस्येते मृत्युरस्मादपैते सत्त्वं घोरादुग्रसेनात्मजान्नः त्राहि त्रस्तान् भृत्यभित्रासहासि रूपं चेदं पौरुषं ध्यानधिष्ण्यं मा प्रत्यक्षं मां सदृशां कृषेष्ठाः जन्मते मय्यसौ पापो मा विद्यान्मधुसूदन समुद्विजे भवद्धेतो कंसादहमधीरधीः उपसंहर विश्वात्पन्नदो रूपमलौकिकं शङ्खचक्रगदापद्मश्रियाजुष्टं चतुर्भुजं विश्वं यदेतत्स्वतनो निशान्ते यथावकाशं पुरुषः परो भवान् बिभर्ति सोऽयं मम गर्भगोऽभूत् अहो नृलोकस्य विडम्बनं हि तत् श्रीभगवानुवाच त्वमेव पूर्वसर्गे भूः पृश्निस्वायं भुवे सति तदायं सुतपा नाम प्रजापतिरकल्मषः युवां वै ब्रह्मणादिष्टौ प्रजासर्गे यदा ततः सन्नियम्येन्द्रियग्रामन्ते पाथे परमन्तपः वर्षवातातपहिमघर्मकालगुणाननो सहमानौ श्वासरोधविनिर्धूतमनोमलौ शीर्णवर्णानिलाहारावुपशान्तेन चेतसा मत्तः कामानभीप्सन्तौ मदाराधनमीहतुः एवं वां तप्यतोस्तीव्रं तपः परमदुष्करं दिव्यवर्षसहस्राणि द्वादशेयुर्मदात्मनोः तदा वां परितुष्टोऽहममुना वपुषा नघे तपसा श्रद्धया नित्यं भक्त्या च हृदि भावितः प्रादुरासं वरदराड्युवयोः कामदित्सया व्रियतां वर इत्युक्ते मादृशो वां वृतः सुतः अजुष्टग्राम्यविषया वनपत्यौ च दम्पती नवव्राथेपवर्गं मे मोहितौ मम मायया गते मयि युवां लब्ध्वा वरं मत्सदृशं सुतं ग्राम्यान् भोगान् भुञ्जाथां युवां प्राप्तमनोरथौ अदृष्ट्वान्यतमं लोके शीलौदार्यगुणैः समम् अहं सुतो वामभवं वृष्णिगर्भ इति श्रुतः तयोर्वां पुनरेवाहमदित्यामासकश्यपात् उपेन्द्र इति विख्यातो वामनत्वाच्च वामनः तृतीयेऽस्मिन् भवेऽहं वै तेनैव वपुषाथवां जातो भूयस्तयोरेव सत्यं मे व्याहृतं सति एतद्वान्दर्शितं रूपं प्राग्जन्मस्मरणाय मे नान्यथा मद्भवं ज्ञानं मर्त्यलिङ्गेन जायते युवां मां पुत्रभावेन ब्रह्मभावेन चासकृत
चिन्तयन्तौ कृतस्नेहौ यास्येथे मद्गतिं पराम्। श्रीशुक उवाच इत्युक्त्वा सीद्धरिस्तूष्णीं भगवानात्ममायया पित्रोः सम्पश्यतोः सद्यो बभूव प्राकृतः शिशुः। ततश्च शौरिर्भगवत्प्रचोदितः सुतं समादाय ससूतिकागृहात्। यदा बहिर्गन्तुमियेष तर्ह्यजाया योगमाया जनिनन्दजायया तया हृतप्रत्यय सर्ववृत्तिषु द्वास्थेषु पौरेष्वपि शायितेष्वथा द्वारस्तु सर्वाः पिहिता दुरत्यया बृहत्कपाटाय सकीलशृङ्खलैः। ताः कृष्णवाहे वसुदेव आगते स्वयं व्यवर्यन्त यथा तमोरवेः। ववर्षपर्जन्यवुपांशुगर्जितः शेषोन्वगाद्वारि निवारयन् फणैः। मघो निवर्षत्यसकृद्यमानुजा गम्भीरतो यौघजवोर्मिफेनिला भयानका वर्तशताकुला नदी मार्गं ददौ सिन्धुरिव श्रियः पतेः। नन्दौ व्रजं शौरिरुपेत्य तत्र तान् गोपान् प्रसुप्तानुपलभ्य निद्रया सुतं यशोदाशयने निधाय तत्सुतामुपादाय पुनर्गृहानगात्। देवक्याः शयनेऽन्यस्य वसुदेवोऽथ दारिकाम् प्रतिमुच्य पदोर्लोहमास्ते पूर्वपदावृतः। यशोदानन्दपत्नी च जातं परमबुध्यता न तल्लिङ्गं परिश्रान्ता निद्रयापगतस्मृतिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे कृष्णजन्मनि तृतीयोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।